वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः आदौ स्वागतं याहरामि। अहं एसएलपी आंजनेय शर्मा। अद्य यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषायाः अन्तिमम् अंशं व्याख्यास्यामि। इत्युक्ते यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषायां कश्चन अंशः पूर्वपाठे अध्यापितः, इदानीम् अवशिष्टांशः अस्मिन् पाठे अध्याप्यते इति भावः। इदानीं पाठ्यांशस्य मुख्याः अंशाः यदागमपरिभाषायाः पूर्वपाठे उक्तस्य अंशस्य किञ्चित् स्मारणम्, अनन्तरं स एव उपोद्घातः, अनन्तरम् एतत् परिभाषाश्रयणे नेटि इत्यादि सूत्राण्यपि गमकानि सन्ति, स्थानिवत् सूत्रेणैव गतार्था इयं परिभाषा इति मतस्य दूषणं, अनागमकानां सागमकाः आदेशा भवन्ति इत्यस्य अर्थः, इयं परिभाषा दाद्धाघवदाप् इति सूत्रे भाष्ये उपवर्णिता इत्येते अंशाः मुख्यतया प्रतिपाद्यन्ते। प्रसङ्गवशात् अन्येपि केचन अंशाः अत्र प्रतिपाद्यन्ते। अत्र उपोद्घातः यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति परिभाषायाः प्रथमपाठे किमर्थं स्वीकृता एषा परिभाषा, परिभाषार्थः कः, प्रणिदापयतीत्यादौ लक्ष्ये समन्वयः, प्रणिदारयतीत्यादौ अतिप्रसक्तिवारणम् इत्युक्ते परिभाषायाः अतिप्रसक्तिवारणम्, आनेमुक् इत्यनेन परिभाषायाः अनित्यत्वज्ञापनम्, अनित्यत्वज्ञापनस्य फलानि च दिदीये जहार इत्यादीनि इति एते विषयाः पूर्वपाठे व्याख्याताः। आनेमुक् इत्यनेन वर्णग्रहणे अस्याः अप्रवृत्तिः इति कल्पना नोचिता इत्यंशेऽपि कश्चन भागः पूर्वं व्याख्यातः। इतः परं विद्यमानाः अवशिष्टाः विषयाः अस्मिन् पाठे व्याख्यायन्ते। केचिद् वदन्ति आनेमुक् इति मुग्विधानं वर्णग्रहणे यदागमपरिभाषा न प्रवर्तते इति ज्ञापयति इति। तेन दिदीये जहार इत्यादौ यणाद्यभावरूपं फलं सिध्यति इत्यादि तन्मतं बहुभिः युक्तिभिः निरस्तम्। तत्र तास्यनुदात्ते निददुपदेशात् इत्यादि सूत्रे अदुपदेशभक्तः तद्ग्रहणेन ग्रहीष्यते इति भाष्यविरोधः एकः। तत्र पच आन इत्यत्र अकारस्य विहितः मुगागमः, इत्युक्ते मुगागमविशिष्टः अकारः अम् इति, अकारग्रहणेन ग्रहीष्यते इति तत्र अदुपदेशभक्तः तद्ग्रहणेन ग्रहीष्यते इति तत्र भाष्ये उक्तं। तेन भाष्येण सह विरोधो भवति यदि वर्णग्रहणे एषा परिभाषा न प्रवर्तते इति कल्प्येत। यतोहि इदानीं मुगागमः अकारस्य जातः मुगागमः, तद्विषये यदि वर्ण परिभाषा न प्रवर्तेत तदा न अदुपदेशभक्तः तद्ग्रहणेन ग्रहीष्यते इति कथनम् अयुक्तं भवति खलु, अतः तद् तेन सह विरोधो भवति। एवं नमो ह्रस्वादचि इति सूत्रभाष्यविरोधोऽपि भवति। कथमिति चेत् तत्र
ङमन्तपदावयवस्य ह्रस्वात्परस्य ङमो ङमुट् इति मध्ये विचारावसरे एतादृशार्थः स्वीकृतः। एतादृशम् अर्थम् आश्रित्य कुर्वन् आस्ते इत्यत्र ङमः नकारस्य ङमुडागमे इत्युक्ते नकारः पूर्वतया आगमरूपेण भवति नुट् आगमो भवति तेन नकारे टित्वात् आद्यवयवे कुर्वन् न आस्ते इति दशायां अन्त्यस्य नकारस्य पदान्तत्वात् पदान्तस्य इति सूत्रेण णत्वनिषेधे कुर्वन् नास्ते इति रूपं भवति इति स्थितिः। परन्तु अत्र शङ्का वर्तते अत्र आगमस्य पूर्वनकारस्य पदान्तत्वाभावेन पदान्तस्येति निषेधः अप्रवृत्य णत्वं कुतो न भवति इति आशंका कृता। एवम् आशंकां कृत्वा यदागमपरिभाषया तत्र आगमनकारे पदान्तत्वादिदेशेन णत्ववारणं भवति इति समाधानं कृतम्। अत्र एकः अंशः ज्ञातव्यः यदागमपरिभाषया आगमविशिष्टे आगमिधर्माः बोध्यन्ते इत्येव अर्थः पूर्वम् अस्माभिः ज्ञातः। तस्याः परिभाषायाः अन्योप्यर्थः उक्तः भाष्यकारेण आगमिधर्माः आगममात्रेऽपि बोध्यन्ते इत्यपि तस्याः परिभाषायाः अर्थः स्वीकृतः भाष्यकारेण। तथा च तम् अर्थम् आश्रित्य कुर्वन् आस्ते इत्यत्र नकारे यत् पदान्तत्वमस्ति तत् पदान्तत्वं तस्य आगमभूते नकारेऽपि अनया परिभाषया भवति तेन तस्यापि पदान्तस्य इति सूत्रेण णत्वनिषेधे कुर्वन्नास्ते इति रूपं भवति इति तत्र भाष्यकारैः समाधानम् उक्तम्। यदि वर्णग्रहणे एषा परिभाषा न प्रवर्तते तदा अनेन भाष्येण सह विरोधो भवति। एवं स्थानेन्तरतमः इति सूत्रे भाष्ये रुवर्णस्य गुणवृद्धिप्रसङ्गे सर्वप्रसङ्गः अविशेषात् इति शङ्का कृता। ततः बहु विचार्य रुकारस्य स्थाने अरारौ गुणवृद्धिः भवतः इति सिद्धान्तितम्। अर्थात् रुकारस्य स्थाने अकारः गुणः आकारः वृद्धिश्च भवति। एतौ गुणवृद्धिः अकार आकारौ उरण्ड्रपरः इत्यनेन रेफपरकतया प्रवर्तेते इत्युक्ते रेफः तत्र आगमतया भवति। रेफविशिष्टः अकारः गुणः इति रेफविशिष्टः आकारः वृद्धिः इति च स्वीकार्यं प्रकृतपरिभाषया इति स्थानेन्तरतमसूत्रभाष्य आशयः। वर्णग्रहणे यदागमपरिभाषा यदि न प्रवर्तते तदा एतद्भाष्यविरोधोऽपि भवति। एवं रदाभ्यां निष्ठातो नः पूर्वस्य च दः इति सूत्रभाष्यविरोधोऽपि भवति। तत्र गुणो भवति वृद्धिर्भवति रेफश्राः गुणवृद्धिसंज्ञकः अभिनिर्वर्तते इत्युक्त्वा रेफविशिष्टे अकारे आकारे च गुणत्वादिकं स्वीकृतम् अनया परिभाषया। वर्णग्रहणे यदागमपरिभाषा न प्रवर्तते चेत् एतद्भाष्यविरोधश्च भवति। न च अकारादेर्वर्णस्य वर्णान्तरम् अवयवः कथम् इति वाच्यम्। इदानीं काचन शङ्का भवति भोः तत्र यदागमपरिभाषया कस्यचन आगमिनः अन्यः वर्णः अवयवतया आद्यवयवतया वा अन्तावयवतया वा कुत्रापि अवयवतया विधीयते आद्यन्तकुटकितौ इत्यादि सूत्रैः। यदा अवयवतया विधीयते यदागमपरिभाषया तद्ग्रहणेन ग्रहणं भवति इति भवद्भिरुपवर्ण्यते। परन्तु वर्णस्य वर्णान्तरं कथम् अवयवो भवति तेषां तु निरवयवत्वात् स्वतन्त्रपदार्थत्वात् अवयवावयविभावः न सङ्गच्छते इति तत्र शङ्का जाता। एतादृशशङ्का न कार्या यतोहि
पाणिनिः स्वशास्त्रे प्रक्रियानिर्वाहाय आद्यन्तौटकितौ मिदचोन्त्यात्परः इत्यादि सूत्रैः वर्णानाम् अवयवत्वं पाणिनिना बोधितम्। अतः अस्माभिः अवयवत्वं स्वीकार्यम्। पुनः शंका जायेत, असंभवी अर्थः पाणिनिनापि कथं पाणिनिः बोधयति इति चेत्, तत्र असंभवात् अवयव सदृशो भवति इत्यर्थः स्वीकार्यः पाणिनेः अभिमतः इति। इत्युक्ते टित् यस्य विहितः सः तस्य आद्यवयव आदिर्भवति, अवयव सदृशो भवति, एवं कित् अन्तावयव सदृशो भवति इत्यर्थो भवति इति पाणिनेर अभिप्रायः इत्यस्माभिर्ज्ञातव्यम्। एतादृशबोधनं तु स्वशास्त्रीयप्रक्रिया निर्वाहाय इति ज्ञातव्यम्। इदानीं प्रथमतः एतत् पश्यामः, अतश्च पूर्वं दर्शितरीत्या बहुभाष्यविरोधात् वर्णग्रहणे यदागमपरिभाषा न प्रवर्तते इति तु ज्ञापयितुं न शक्यते, किन्तु वर्णग्रहण आनेमुक् इति मुग्विधानसामर्थ्यात् एषा परिभाषा अनित्या इत्येव ज्ञापनीयं। तेन यत्र यत्र एषा परिभाषा एतत् परिभाषा प्रवृत्तौ दोषाः भवन्ति, ते दोषाः वारणीयाः इति सिद्धम्। इदानीम् अन्यो विषयः, यदागमपरिभाषायाः अनित्यत्वे ज्ञापिते काचन शङ्का जायते, लोकन्यायसिद्धायाः अपि अस्याः आनेमुक् इति मुग्विधानसामर्थ्यात् अनित्यत्वेन गृहीतायाः परिभाषायाः सर्वथा अत्र शास्त्रे अनाश्रेणे किमपि बाधकं वर्तते वा? भवतु, लोकन्यायेन सिद्धा एषा परिभाषा, लोकन्यायसिद्धापि अत्र शास्त्रे नाश्रीयते इत्युच्यते चेत् किमपि बाधकं वर्तते वा इति शङ्का कस्यापि भवति चेत् तस्य समाधानम् एवं, तत्र बाधकं वर्तते इति। यदागमपरिभाषायाः अत्र शास्त्रे सर्वथा अनाश्रयणे नेटि इत्यादि सूत्राणां वैयर्थ्यप्रसङ्गः। तथा हि नेटि इति सूत्रेण इडादौ सिचि परे हलन्तलक्षणावृद्धिः निषिध्यते, यथा मा भवान् अतीत् अपटीत् इत्यादि। तत्र अत्र शास्त्रे अस्याः परिभाषायाः अनाश्रयणे अपटीत् इत्यादौ अपट् इस् ईत् इत्यादौ इड्विशिष्टस्य सिज्ग्रहणेन अग्रहणात्, यदागमपरिभाषा नास्ति चेत् इड्विशिष्टः सिच् सिज्ग्रहणेन न गृह्यते, एवं सिज्ग्रहणेन अग्रहणात् इटाव्यवधानेन सिच् परत्वाभावात् वदव्रज हलन्तस्याचः इति हलन्तलक्षणवृद्धेः अप्रवृत्तौ नेटि इति निषेधकरणं व्यर्थं स्यात्। एतद्व्यर्थं सत् यदागमपरिभाषा अत्र शास्त्रे आद्रियते इति ज्ञाप्यते। यदागमपरिभाषायां ज्ञापितायाम् इड् विशिष्टस्यापि सिचित्वात् तत्र वृद्धौ प्राप्तायां तद्वारणार्थं कृतं नेटीति सूत्रं चरितार्थं भवति। एवं नेरनिटि इति सूत्रमपि एतत् परिभाषासत्त्वे ज्ञापकं। तत्र अनिडादौ आर्धधातुके परे नेर्लोपः भवति इति बोधयति इदं सूत्रं। तत्र कार्यते इत्यादीनि उदाहरणानि, क्रुञ् धातोः णिचि कारि इति जाते, तस्मात् लटि यकि सार्धधातुके यक् इति, कारि याते इति स्थिते अनिडादि आर्धधातुकं परम् अस्ति इति कृत्वा णेः लोपे कार्यते इति भवति। परन्तु अनिटि इति किमर्थम् उक्तम् इत्युक्ते इडादि अर्धधातुके परे णेः लोपो न भवति इति सूचनार्थं। तेन कारयितव्यम् इत्यादौ णिलोपो न भवति। कृञ् धातोः णिचि कारि इति जाते, तस्मात् तव्यप्रत्यये तस्य इडागमे कारि इतव्य इति जाते, अत्र इडादि सा इडाद्यार्थधातुकं परम् अस्ति इति कृत्वा निलोपो न भवति। तेन गुणे अयादेशे कारयितव्यम् इति रूपम् इष्टं सिध्यति।
परन्तु इदानीं यदि यदागम परिभाषा अत्र शास्त्रे नाश्रीयेत तदा मा इड् विशिष्टस्य तव्यप्रचयस्य अर्धधातुकत्वाभावात् तव्यप्रचयस्य इटा व्यवधानात् नेरदिटीति सूत्रं नैव प्रवर्तते अतः तत्र तद्वारणार्थं कृतं अनिति इति पदं व्यर्थं स्यात् तद् व्यर्थं सत् यदागम परिभाषां ज्ञापयति यदागम परिभाषा ज्ञापने इड् विशिष्टस्य तव्यप्रचयस्य तव्य पदेन ग्रहणात् तत्रापि अर्धधातुकपरत्वम् आश्रित्य नेरनिटि इति सूत्रेण अनिटि इति चेतद् रहितेन लोपे प्राप्ते तद्वारणार्थं कृतम् अनिटि इति पदं सार्थकं भवति तथा च शास्त्रीयप्रमाणसिद्धायाः अस्याः परिभाषायाः अनित्यत्वेपि अत्र शास्त्रे एषा परिभाषा क्वचिदाश्रीयते इति लभ्यते अतएव नेटि इत्यादिकं चरितार्थम् इति प्रघट्टकस्यास्य भावः स्थानिवत्सूत्रेणैव गतार्थ इयं परिभाषा इति मतस्य दूषणं स्थानिवत्सूत्रेणैव गतार्थत्वात् इयं परिभाषा निष्फला इति केचिद् वदन्ति तेषाम् अभिप्रायः अस्माभिः पूर्वं ज्ञातव्यः दाधाघवदाप् इति सूत्रे भाष्ये उक्तं युक्तं पुनः नित्येषु नाम शब्देषु आगमशासनं स्यात् न नित्येषु नाम शब्देषु कूटस्थैः अविचालिभिः वर्णैर्भवितव्यम् अनपायोपजनविकारिभिः आगमश्च शब्दोपजनः इति आदेशवादी नित्येषु आगम विरोधः इति आगमवादिनम् आक्षिपति अत्र एकः अंशः ज्ञातव्यः तत्र शब्दाः नित्याः इति वैयाकरणानां सिद्धान्तः नित्येषु शब्देषु आगमः वा आदेशः वा नैव सम्भवन्ति यदि कश्चन आगमः अन्यः वर्णः अवयवतया आगच्छति अथवा विद्यमानः नश्यति अन्यः तस्थाने आगच्छति एवं कथने नित्यत्वस्य भङ्गो भवति अतः किं करोति इत्युक्ते वस्तुतः सिद्धान्तम् अहं वदामि तत्र वस्तुतः किञ्चिद् वर्तते तम् अपनीय तं निवर्त्य अन्यः तस्थाने आगच्छति इत्यादिकं तु केवलं प्रक्रियानिर्वाहाय उच्यते सिद्धान्तस्थितिस्तावत् तत्र बुद्धिविपरिणामः तादृश शब्दप्रसङ्गे तादृशशब्दबुद्धिप्रसङ्गे एतादृशशब्दबुद्धिः कार्या इति तत्रैव केवलं बुद्धौ एव एतादृशविपरिणामः वस्तुतः शब्दे कोऽपि विपरिणामः नास्ति स्थान्यादेशभावो वा आगमागमिभावो वा नास्ति इति अत्र वर्ण्यते एतादृशसन्दर्भे आदेशवादी इत्युक्ते आदेशवादी मन्यते यदि आदेशाः उच्यन्ते तत्र बुद्धिविपरिणामेन अनित्यत्वप्रसङ्गः वारयितुं शक्यते आगमस्वीकारे न शक्यते इति मन्यते केवलम् एकदेशिनाम् एषा चर्चा अतः आगमवादी आदेशवादी इति पदद्वयस्य उपयोगं करोमि कृपया तद्दृश्च भवद्भिः द्रष्टव्यम् आगमश्च शब्दोपजनः इति आदेशवादी नित्येषु आगमविरोधः इति आगमवादिनम् आक्षिपति ततः आगमवादी तत्रापि स्थानिनम् अपनीय आदेशः क्रियते भवता आदेशवादिनापि किञ्चित् कञ्चित् शब्दम् अपनीय तत्स्थाने अन्यः क्रियते तत्रापि अनित्यत्वं भवति खलु इति अनित्यत्वप्रसङ्गः इति परपक्षेपि तमेव दोषं दर्शयति तदुपरि बाढं युक्तं शब्दान्तरैः भवितव्यं तत्र शब्दान्तरे शब्दान्तरस्य प्रतिपत्तिः नाम बुद्धिः युक्ता इति आदेशवादी स्वपक्षे दोषं परिहृतवान् अर्थात् अनागमकानां स्थाने सागमका भवन्ति इति तस्य अभिप्रायः तत्र कैयटः वदति प्रसङ्गवाचि स्थानशब्दः न निवृत्तिवाचि ततश्च सन्त एव प्रयोगे नित्याः शब्दाः
न तो अस्माभिः प्रक्रिया द्वारा निष्पाद्यन्ते संत एव प्रयोगे नित्या शब्दाः बुद्धियुन्मज्जन निमज्जन द्वारेण प्रतिपाद्यन्ते आगमस्तु अवस्थितस्य अपूर्वः क्रियमाणः नित्यत्वं विरुणद्धि इति ततश्च भाष्ये उक्तम् इत्युक्ते तावत्पर्यन्तं कैयटः भाष्यस्य भावं वर्णितवान् ततः भाष्ये उक्तम् आदेशास्तर्हि इमे भविष्यन्ति अनागमकानां सागमकाः भवन्ति तत्कथं सर्वे सर्वपदादेशा दाक्षीपुत्रस्य पाणिनेः एकदेशविकारैः नित्यत्वं नोपपद्यते इति सिद्धान्तिना उक्तं सर्वे सर्वपदादेशाः इत्युक्ते अत्र पदशब्दस्य अर्थवान् इत्यर्थः अर्थवतः स्थाने सर्वे आदेशाः भवन्ति पाणिनेर्मते एकदेशविकारः स्वीक्रियते चेत् शब्दस्य नित्यत्वं विहन्यते इति तस्य सामान्यतः अर्थः आगमत्वेन विधीयमानाः अपि आदेशसदृशाः इति तदर्थः ततश्च शब्द नित्यत्वपक्षे प्राप्तदोषवारणाय उक्तरीत्या अनागमकानां सागमकाः आदेशा भवन्ति इति भाष्यकारैः सिद्धान्तः कृतः अयं परमसिद्धान्तः न प्रकृतप्रक्रियोपयोगी तत् तथा तिष्ठतु ये पर एतत् परमसिद्धान्तत्वेन अजानन् कश्चित् केवलं तत् स्वीकृत्य तत् सिद्धान्तानुरोधेन आगमिधर्माणाम् आगमविशिष्टेषु स्थानिवद्भावेन अतिदेष्टुं शक्यतया नेटि इत्यादीनां चारितार्थ्यसम्भवे तेषां ज्ञापकत्वं न सम्भवति एवञ्च स्थानिवद्भावेनैव इष्टसिद्धौ यदागमपरिभाषायाः अत्र शास्त्रे आश्रयणं निष्फलम् इति अभिप्रैति कश्चित् इदानीं यः कश्चित् एवम् उक्तवान् तस्य कृते एवं अनागमकानां सागमकाः आदेशाः भवन्ति इत्यस्य वस्तुतः अर्थः कः इति इदानीं विव्रियते आर्धधातुकस्य इड्वलादेः इत्यस्य वलादेः आर्धधातुकस्य इडागमः इत्यर्थे जाते आगमविधानेन शब्दानां नित्यत्वानुपपत्तिरूप अर्थापत्तिमूलकवाक्यान्तरकल्पनेन इड्रहितबुद्धिप्रसङ्गे सेड् बुद्धिः कर्तव्या अर्थात् बुद्धिविपरिणाममात्रं न तु स्थान्यादेशिभावः इति अनागमकानां सागमकाः आदेशाः इत्यस्य अर्थः न तु पूर्वोक्तरीत्या आगमिधर्माणाम् आगमविशिष्टेषु स्थानिवत्सूत्रेण अतिदेशः इति अनागमकानां सागमकाः आदेशा इत्यस्य उक्तार्थस्वीकारादेव आदेशेष्विव आगमस्थलेऽपि बुद्धिविपरिणामे न शब्दनित्यत्वहानिः इति अस्य प्रघट्टकस्य आशयः तत्र स्थान्यादेशभावः द्विविधः वर्तते श्रौतः स्थान्यादेशभावः आनुमानिकः स्थान्यादेशभावः इति श्रौतः इत्युक्ते सूत्रे स्थानषष्ठ्यन्तत्वेन यः निर्दिष्टः सः स्थानी यः प्रथमान्ततया निर्दिश्यमानः सन् तस्य स्थाने विधीयते सः आदेशः अनयोः मध्ये स्थान्यादेशभावः श्रौतस्थान्यादेशभावः इत्युच्यते तद्वारा सूत्रोक्त स्थान्यन्तस्य आदेश सूत्रोक्त आदेशान्तः आदेशो भवति इति किञ्चित् वाक्यं परिकल्प्यते शब्दनित्यत्व रक्षणार्थं शब्द अनित्यत्व दोषपरिहारार्थम् एवं कल्प्यते तादृशवाक्येन इदानीं परिकल्पितं वाक्यं आनुमानिकस्थान्यादेशभावबोधकं वाक्यम् इत्युच्यते तथा च आनुमानिकस्थान्यादेशभावस्य स्पष्टत्वात् स्थानिवत्सूत्रेण गतार्थत्वदोषः तदवस्थ एव इति शङ्का तथैव अस्ति खलु इति चेत् तस्य समाधानं तु एवम् अनुपपत्तिरूप अर्थापत्तिमूलकवाक्यान्तरकल्पनेन
अनुमितस्य स्थान्यादेशभावस्य स्थानिवत्सूत्रे ग्रहणं नास्ति इति। ईदृशस्य आदेशस्य स्थानिवत्सूत्रे अग्रहणेन तद् अप्रवृत्तौ अपटीत् इत्यादौ इटा व्यवधानेन सिच्परत्वाभावात् वृद्धेः अप्राप्त्या नेटीति तन्निषेधः व्यर्थः सन् अत्र शास्त्रे यदागमपरिभाषायाः प्रवृत्तिं ज्ञापयति इति। ननु स्थानिवत्सूत्रे अर्थापत्तिमूलकवाक्यान्तरकल्पनानुमित आदेशस्यापि ग्रहणमस्तु, ततश्च आगमविशिष्टे आगमिधर्मातिदेशस्य स्थानिवत्सूत्रेणैव लाभात् यदागमपरिभाषाश्रयणं निष्फलम् इति शङ्का पुनः जायते। तत्र एवमुच्यते, एरुः इत्यादौ, एरुः इत्युक्ते इवर्णस्य लोटः इकारस्य स्थाने उकारो भवति, भवति इत्यत्र ति इत्यत्र यः इः तस्य स्थाने उः भवति, भवतु इति रूपं भवति इति पूर्वं ज्ञातव्यम्। एरुः इत्यादौ इ उ इत्येतयोः अवयवयोः श्रौतस्थान्यादेशभावेऽपि नित्यत्वानुपपत्तिमूलकः समुदाययोरपि सः स्थान्यादेशभावः कल्प्यते। तिबुद्धौ तु बुद्धिः कार्या इति तत्र बोधो जायते। एवम् आगमस्थले आर्धधातुकस्येड्बलादेः इति सूत्रस्थेन आद्यन्तौ टकितौ इत्यनेन एकवाक्यतया आर्धधातुकस्य आद्यवयवः इट् इत्यर्थे प्राप्ते नित्यत्वा अनुपपत्तिमूलकवाक्यान्तरकल्पनेन केवलतव्यबुद्धौ प्रसक्तायाम् इकारादिः तव्यः साधुः, तव्यबुद्धिप्रसङ्गे इतव्यबुद्धिः कार्या इति बोधो भवति। आदेशवत् अत्रापि बुद्धिविपरिणाममात्रस्यैव सत्त्वेन न नित्यत्वहानिः, आगमस्थलेऽपि नित्यत्वहानिर्नास्ति। इडादीनाम् अवयवत्वेन विधानेऽपि नित्यत्वरक्षणाय निरवयवसावयवबुद्ध्योः विपरिणाममात्रेण कल्पितः आदेशत्वव्यवहारो गौणः। यथा आदेशस्थले कल्प्यमानस्थान्यादेशभावेन श्रौतस्थान्यादेशभावस्य न त्यागः, तथा अत्रापि अत्रापि इत्युक्ते आगमस्थलेऽपि श्रौत अवयवावयविभावस्य न त्यागः। अत एव यदागमपरिभाषा निराबाधं प्रवर्तते। स्थानिवदिति सूत्रे आदेशग्रहणसामर्थ्यात् श्रौतस्थान्यादेशभाव अनुपपत्तिमूलकतया कल्प्यमानस्थान्यादेशभावस्थले एव स्थानिवत्सूत्रस्य प्रवृत्तिः, न तु आगमस्थले नित्यत्वानुपपत्तिमूलकतया कल्प्यमानस्थान्यादेशभावे। स्थानिवत्सूत्रे स्थानिवदनल्विधौ इत्युक्तेपि कः स्थानिवद्भवति इत्युक्ते आदेशः इति अर्थात् सिद्ध्यति, पुनः आदेशग्रहणात् ज्ञायते। अत्र न केवलं श्रौतस्थान्यादेशभावः, आनुमानिकस्थान्यादेशभावोऽपि अत्र स्वीक्रियते इति आदेशग्रहणसामर्थ्यात् तत्र गृह्यते। आगमस्थले तु तादृशं किमपि नास्ति, अतः आगमस्थले श्रौत आगमागमिभाव एव अनुश्रियते, कल्पितस्थान्यादेशभावस्य तु स्थानिवत्सूत्रे ग्रहणं नास्ति इति भावः। ईदृशस्थान्यादेशभावे स्थानिवत्सूत्रस्य प्रवृत्तेः अभावादेव लावस्थायाम् अडिति भाष्यकारीयसिद्धान्तः सङ्गच्छते। तथा हि असिद्धवदत्राभात् इति सूत्रप्रयोजननिरूपणावसरे भाष्ये तास्तिलोप इन् यणादेश अडाड्विधौ इति वार्तिककृता उक्तम्। आसन् इत्यत्र अस्तेः श्नसोरल्लोपः इत्यल्लोपोत्तरम् अनजादित्वात् अजादित्वाभावात् आडागमो न प्राप्नोति, एवम् आयन् इत्यत्रापि अन्तरङ्गत्वात् इणो यणि अनजादित्वात् आट् न प्राप्नोति। तदर्थम् असिद्धवदत्राभात् इति सूत्रस्य आवश्यकत्वम् इति तदर्थः। अतो भाष्यकृता ततः भाष्यकृता उक्तं सर्वेषामेष परिहारः उपदेश इति वर्तते, तत्र उपदेशावस्थायामेव अडाटौ भवतः इति समाधाय वार्तिकप्रयोजनं निरस्तम्। यदि आगमस्थले शब्दनित्यत्वानुपपत्तिमूलकतया कल्प्यमान
स्थान्यादेश भावेपि स्थानिवत् सूत्रस्य प्रवृत्तिः स्यात् तर्हि आदेशवत् आगमस्थलेपि स्थानिबुद्ध्या कार्यप्रवृत्त्या स्थानिवृत्ति निर्दिश्यमानत्वस्यापि आगमविशिष्टे अतिदेशेन व्यावर्त्याभावात् स्थानिवत् सूत्रविषये निर्दिश्यमानस्येति परिभाषा न प्रवर्तते तथा सति लावस्थायाम् अटिति भाष्यकारीय सिद्धान्तमाश्रित्य अपिबदित्यादौ लावस्थायामेव अडागमे अ पा लु इत्यवस्थायां केवल पा बुद्धौ प्रसक्तायां अड्विशिष्ट पा बुद्धिः कार्या इति कल्प्यमानस्थान्यादेशभावस्य सत्वेन स्थानिवद्भावेन अडागमविशिष्टे पाधातुत्वबुद्धौ विशिष्टस्य पिबाद्यादेशापत्तौ अपिबत् इति इत्यादि असिध्या लावस्थायाम् अटिति सिद्धान्त असङ्गतिः स्यात्। आगमविषये स्थानिवत्सूत्र प्रवृत्तौ तु लावस्थायाम् अडागमे कृते अड्विशिष्टस्य पाग्रहणेन ग्रहणेपि निर्दिश्यमानपरिभाषायाः अत्र प्रवृत्तौ बाधकाभावेन तया निर्दिश्यमानस्य पा इत्यस्यैव पिबादेशे अपिबत् इत्यादि सिद्ध्या न लावस्थायाम् अडाटौ इति भाष्यकारीय सिद्धान्त असङ्गतिः इति। अत्र काचित् शङ्का, अनुपपत्तिमूलकतया कल्प्यमानस्थान्यादेशभावे स्थानिवत्सूत्रस्य अप्रवृत्तिस्वीकारे येरुः इत्यादौ आनुमानिकस्थान्यादेशभावविषयेऽपि तदप्रवृत्तौ पचतु इत्यादौ तुशब्दे तिङ्क्त्वाभावेन समुदायस्य पदत्वं न स्यात् इति। कस्यचित् पुनः शङ्का एवं जायेत, तत्रेदं समाधानं, स्थानिवत् अनल्विधौ इत्युक्त्यैव सम्बन्धिशब्दमहिम्ना। स्थानिवत् इत्युक्ते कः स्थानिवत् भवति? आदेशः स्थानिवत् भवति। यथा पितृ पुत्र इत्यादि शब्दाः सम्बन्धिशब्दाः, एवं स्थानी आदेश प्रभृतेः शब्दाः अपि सम्बन्धिशब्दाः। अतः स्थानिवत् इत्युक्ते अर्थात् आदेशः इति लभ्यते। स्थानिवत् इत्युक्त्यैव सम्बन्धिशब्दमहिम्ना आदेशलाभे। पुनः आदेशग्रहणसामर्थ्यात् श्रौतस्थान्यादेशभाव अनुपपत्तिमूलकतया कल्प्यमान आनुमानिकस्थान्यादेशभावे च स्थानिवत्सूत्रस्य प्रवृत्तिः इति फलति। आगमस्थलीये तत्र तस्य न प्रवृत्तिः इति उपपादितं प्राक्। येरुः इत्यस्य इकारस्य स्थाने उकारो भवति इत्यर्थस्वीकारे शब्दनित्यत्वभङ्ग इति श्रौतस्थान्यादेशभावस्य अनुपपत्या तन्मूलकतया इकारान्तबुद्धौ उकारान्तबुद्धिः कार्या इति कल्प्यमानवाक्यात् आनुमानिकस्थान्यादेशभावः सिध्यति। आदेशग्रहणसामर्थ्यात् तस्य श्रौतस्थान्यादेशभाववत् स्थानिवत्सूत्रे ग्रहणेन पचतु इति विशिष्टस्य तिङन्तत्वनिबन्धनपदत्वं च सिध्यति। यथा आदेशस्थले कल्प्यमानस्थान्यादेशभावेन श्रौतस्थान्यादेशभावस्य न त्यागः, तथा आगमस्थले कल्प्यमानस्थान्यादेशभावेन श्रौत आगमागमिभावस्य न त्यागः। तेन यदागमपरिभाषाया तत्र न असङ्गतिः। इत्युक्ते यदागमपरिभाषास्वीकारे एव आगमविशिष्टे आगमिधर्माणां सिद्धिः भवति। यदागमपरिभाषां विना स्थानिवत्सूत्रेण अयमंशः न सिध्यति इति भावः। इयं परिभाषा दाधाघवदाप् इति सूत्रे भाष्ये उपवर्णिता। इयं सर्वापि परिभाषा भाष्योपारूढा, भाष्यवार्तिकयोगनुपदिबद्धानि अत्र उपवर्ण्यन्ते इति आदौ उक्तं खलु परिभाषेन्द्रशेखरकारेण। तदर्थं भाष्योपारूढत्वम् अस्माभिः प्रदर्शनीयं, कथम् एषा भाष्योपारूढा
कुत्र भाष्ये इयं परिभाषा उपवर्णिता वर्तते इति इदानीं पश्यामः। दाधाघवदाप इति सूत्रे भाष्ये एषा परिभाषा स्पष्टं उपवर्णिता वर्तते। तत्र दा रूपाः धारूपाः धातवः घुसंज्ञकाः भवन्ति इति खलु तस्य सूत्रस्य अर्थः। तत्र इदानीं प्रनिधारयति प्रनिधारयति इत्यत्रापि दा धा रूपं दृश्यते, अतः तत्रापि दा धा शब्दयोः घुसंज्ञा प्राप्नोति, अतः समान शब्द प्रतिषेधः कर्तव्यः इति एकदेशिना पृष्टं। तत्र समाधानमुक्तं अन्येन समान शब्द प्रतिषेधः अर्थवद्ग्रहणात् इति समाहितं समाधानमुक्तं। समान शब्द प्रतिषेधः नापेक्षितः, कुतः अर्थवद्ग्रहणात् सिद्धं। अर्थवतोः दाधारूपयोः घुसंज्ञा भवति, अनर्थकस्य दाधा शब्दस्य घुसंज्ञा न भवति इति। तथा च इदानीं प्रनिधारयति इत्यत्र द्रू धातोः वृद्धौ दार इति भवति। तत्र वस्तुतः अर्थवान् द्रू धातुः अथवा दार इति अर्थवान्, परन्तु दार मध्ये विद्यमानः दा धार मध्ये विद्यमानः धा शब्दः अनर्थकः। दार इत्यस्यैव अर्थवत्वं न तु तदवयवस्य दा शब्दस्य। एवं प्रनिधारयति इत्यत्र अवयवस्य धार इत्येतदवयवस्य धा शब्दस्यापि घुसंज्ञा नास्ति इति समाधानस्य आशयः। ततः समाधानान्तरमप्युक्तम् अनुपसर्गाद्वा इति। तत्र अनुपसर्गाद्वा इत्यस्य इति वार्तिकस्य अर्थः घुसंज्ञापेक्षया, इत्युक्ते घुसंज्ञावत् शब्दापेक्षया यस्य उपसर्गत्वं तस्मात् परस्य नेः नस्य णत्वं भवति घुसंज्ञकधातौ परे इति नेर्गदनदपद इत्यादि सूत्रस्य अर्थः। नेर्गदनदपद इति सूत्रस्य कः अर्थः? घुसंज्ञकधातुनिरूपित उपसर्गत्ववतः सम्बन्धी यः रेफः तस्मात् परस्य नेः नस्य णत्वं स्यात् घुसंज्ञकधातौ परतः इति। न तु केवलं यस्य कस्य धातोः उपसर्गस्य उपसर्गमादाय नेहणत्वं न भवति इति अत्र प्रत्यासत्या एवमर्थः स्वीकृतः। अत्र दाधापेक्षया प्रशब्दस्य उपसर्गत्वं नास्ति। कुत्र? प्रनिधारयति प्रनिधारयति इत्यत्र दा धा शब्दनिरूपित उपसर्गत्वं प्रशब्दस्य नास्ति, किन्तु दार धार शब्दापेक्षया एव तयोरेव क्रियावाचित्वात्। अतः प्रनिधारयति इत्यत्र दा शब्दं प्रति उपसर्गत्वाभावात् अत्र णत्वप्राप्तिः न भवति इति अस्याः परिभाषायाः अर्थः। एवं परिहारेपि अनन्तरं पुनः शङ्का जाता, एवं प्रणिधापयति प्रणिधापयति इत्यादौ पुकि कृते पकारान्तो दाप् शब्दः अर्थवान् न तु दा शब्दः इति अर्थवत्वाभावेन क्रियावाचित्वाभावात् घुसंज्ञावत् दाधातुनिरूपित उपसर्गत्वस्य प्रादिषु अभावेन नेर्गदनदेत्यादिना नीत्यत्र नकारस्य णत्वं न स्यात् इति शङ्का जाता। पुनः इत्युक्ते
इदानीं दा धातोः णिचि पुगागमे दापि इति जाते अनन्तरं तिप्रच्य लटि तिपि शपि गुणे अयादेशे प्रणिदापयति इति भव प्रणिदापयति अत्र नेर्गदनदपदघुमास्यति इत्यादिना नेः नस्य णत्वं भवति तेन प्रणिदापयति प्रणिधापयति इति इष्टं रूपम् अत्रापि पूर्वोक्तरीत्या शङ्कां करोति यत्र प्रणिधारयति प्रणिधारयति इत्यत्र यदा वा धाधोः अर्थवत्वं नास्ति एवं दाप् इति पुगागमविशिष्टे दाप् धाप् इत्यत्र अवयवीभूत दा धा शब्दयोः क्रियावाचित्वाभावात् तन्रूपित उपसर्गत्वं प्रादीनां नास्ति अतः तत्रापि णत्वं न भवेत् इति शङ्का जाता ततः दाप् इत्यस्य तु अर्थवत्वम् अस्ति परन्तु दाप् इत्यस्य अर्थवत्वेपि तस्य घुसंज्ञा नास्ति यतो घुसंज्ञा कुत्र भवति दारूपाः धारूपाः धातवः घुसंज्ञकाः भवन्ति न तु दाप् रूपः अतः दाप् इत्यस्य क्रियावाचकत्वे घुसंज्ञा नास्ति दा इत्यस्य घुसंज्ञा अस्ति चेदपि तस्य अर्थवत्त्वं नास्ति अतः अत्र दोषः अस्ति इति आक्षेपे जाते तत्र भाष्यकारैः समाधानमुक्तं न वा अर्थवतो ह्यागमः तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथा अन्यत्र इति यद् इत्यनेन समाधानमुक्तम् अस्यैव रूपान्तरम् अस्य अर्थ एव इदानीं यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति रूपान्तरेण अस्माभिरुच्यते भाष्यकारेण यदुक्तं न वा अर्थवतो ह्यागमस्तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथा अन्यत्र यथा अन्यत्र इत्युक्ते लोकेपि अत्र लोके देवदत्तस्य अङ्गाधिक्ये जाते अधिकाङ्गविशिष्टस्यापि देवदत्तग्रहणेन ग्रहणं यथा भवति तथा शास्त्रेपि अर्थवतः डुदायि दाने इत्यत्र दा धातुः धायि धारणपोषणयोः इत्यत्र धा धातुः अर्थवान् दा धातुः दा धातुश्च धा धातुश्च तस्य यदा अङ्गाधिक्यं जातम् अर्तिह्ली अर्तिह्री व्लीरि इत्यादिना पुगागमे कृते अङ्गाधिक्यं जातम् अङ्गाधिक्ये जातेपि लोके अङ्गाधिक्यवतः देवदत्तस्य देवदत्तशब्दग्रहणेन ग्रहणं यथा वर्तते तथा अत्रापि पुगागमविशिष्टस्यापि दाग्रहणेन ग्रहणं भवति अतः दाप् इत्यस्यापि दारूपत्वम् अस्ति इति कृत्वा क्रियावाचकत्वमपि अस्ति इति कृत्वा तत्र घुसंज्ञा भवति अर्थवत्त्वमपि वर्तते तन्निरूपित घुसंज्ञावन्निरूपित उपसर्गत्ववत् परादिघटकरेफात्परस्य नेर्णस्य णत्वं निराबाधं प्रवर्तते इति एवं रीत्या भाष्यकारैः तत्र समाधानम् उक्तम् एवम् अत्र प्रसङ्गात् बहवो अंशाः तत्र व्याख्यातः ते सर्वेपि विषयाः व्याख्यानात् अन्य प्रथमतः विषयं ज्ञात्वा व्याख्यानान्तरेभ्यः तेपि विषयाः भवद्भिः ज्ञातव्याः अतः इयं परिभाषा दाधाघ्वदाप् इति सूत्रे एवं रूपेण अर्थवतो ह्यागमः तद्गुणीभूतस्तद्ग्रहणेन गृह्यते यथान्यत्र इत्येतादृश आकारेण यदागमपरिभाषा अत्र स्पष्टम् उल्लिखिता वर्तते अतः भाष्योपारूढा एषा परिभाषा इति अस्माभिर्ज्ञातव्यम् इदानीम् उपसंहारः एवम् अस्मिन् पाठे एतत् परिभाषाश्रेणे नेटि इति सूत्र नेटि नेरडि नेरनिटि इत्यादि सूत्राण्यपि गमकानि इति स्थानिवत् सूत्रेणैव गतार्था इयं परिभाषा इति मतस्य दूषणम् अनागमकानां सागमकाः आदेशाः इत्यस्य वस्तुतः अभिप्रेतः अर्थः इयं परिभाषा दाधाघवदाप् इति सूत्रे भाष्ये उपवर्णिता
इत्यादयः विषयः प्रसंगात् अन्ये च केचन विषयः अस्माभिः ज्ञाताः मया च अध्यापिताः ये येभ्यः अन्येपि केचन विषयः एतत् परिभाषा संबंधिनः विषयः व्याख्यानादि साहाय्येन अनन्तरं ज्ञातुं शक्यन्ते। एतावता अत्र उपसंहरामि। धन्यवादाः।